गङ्गातरङ्गरमणीयजटाकलापं गौरीनिरन्तरविभूषितवामभागम् नारायणप्रियमनङ्गमदापहारम् वाराणशीपुरपतिं भज विश्वनाथं वाचामगोचरमनेकगुणस्वरूपम् वागीशविष्णुसुरसेवितपादपद्मम् वामेण विग्रहवरेण कलत्रवन्तं वाराणशीपुरपतिं भज विश्वनादं भूताधिपं भुजगभूषणभूषिताङ्गं व्याघ्राजिनां भरतरं जटिलं त्रिनेत्रम् पाशाङ्कुशाभयवरप्रदशूलपाणिम् वाराणशीपुरपतिं भज विश्वनादम् सीतां बाले क्षणातलविशोषितपञ्चबाणं नागादिपारचितभासुरकर्णपुरम् वाराणसी पुरपतिं भज विश्वनादं पञ्चाननं दुरितमत्तमतङ्गजानां नागान्तकं दनुजपुङ्गवपन्नगानां दावानलं मरणशोकजराटवीनां वाराणसीपुरपतिं पुरपतिं भज विश्वनादम् तेजोमयं सगुणनिर्गुणमद्वितीयम् आनन्दकन्दमपराजितमप्रमेयम् नागात्मकं सकल वाराणसीपुरपतिं वाराणशी पुरपतिं भज विश्वनादम् आशां विहाय परिहृत्य परश्य निन्दाम् पापे रथिं च सुनिवार्य मनःसमाधौ आदाय हृत्कमलविद्य गतं परेशम् पुरपतिं भज विश्वनादम् रागादिदोषरहितं स्वजनानुरागं वैराग्यशान्तिनिलयं गिरिजासहायम् माधुर्यधैर्यसुभगं गलराभिरामम् वाराणसीपुरपतिं पुरपतिं भज विश्वनादम् वाराणसी पुरपतेस्तवनं शिवस्य व्याख्यान्तकम् अष्टकमिदं पठते मनुष्य विद्यां श्रियं विपुलसौख्यमनन्तकीर्तिम् सम्प्राप्य देवनिनये लभते च मोक्षम् विश्वनादाष्टकमिदं पुण्यं यप्पटे शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते